सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दवानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवाने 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 वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये।
सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दवानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने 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 वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम्
वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने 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 वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये
सानन्दमानन्दवाने वसन्तुमानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दम् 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 अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने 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 वसन्तमानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दम् अतुपापवृन्दम्
वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने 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 वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तु मानन्दकन्दम् अतुपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये
सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये आनन्दमानन्दवाने वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने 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 वसन्तमानन्दकन्दं हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये
आनन्दमानन्दवाने वसन्तमानन्दगन्धम् हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दम् हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दम् हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये सानन्दमानन्दवाने वसन्तमानन्दकन्दम् हतपापवृन्दम् वाराणसीनाथमनाथनाथम् श्रीविश्वनाथं शरणं प्रपद्ये